हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भृत्वा अच्छदिष्टदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा संवसे ह्रीष्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याहतम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण चम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्रजा भूतामयिदं भवगर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि जिग्लीतवस मे गृहे निजदेवीं मातरं धियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीमन्वगामिनीं यस्यां हिरण्यं विन्देयं गामस्रं पुरुषानहम्। येषुचिः प्रेतो भूत्वा जुहुयादाजमन्वहं श्रियः पञ्चदशञ्च श्रीकामः सततं जपेत् आनन्दं कद्मश्चैव चिक्लीतिति विश्रुतः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मभूरुपद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं मस्ते स्वाजाविगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिवरुणं धनमस्तते वैनतेय सोमं विमतपुत्रः सोमं धनस्य सोमिनो मह्यां ददातु सोमिनि न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कुतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षस्तु ते विभावरिदिवो अभ्यस्य विद्युतः रोहांसु सर्वबीजान्यवब्रह्मद्विषोजहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्वा यासा पद्मासनस्था विपुलघटितटी पद्मभद्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मी दिव्यैर्गजेन्द्रैर्मणिगणगदितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता।